सप्ततिमं दशकं 70 सुदर्शनशापमोक्षः शङ्खचूडवधः अरिष्टवधः च इति त्वयि रसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिका कमितुरम्बिका कानने समेत्य भवता समं निशि निषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमथोन्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं त इह मां व्यधूर्वाहसं भवत्पदसमर्पणात् अमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययौ व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः सखिलशङ्खचूडो बलाः अतिधृतमनुधृतः तमथ मुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाम् अमृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः भोजराजभृतकस्त्वथ कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्ठुनिनादः तिष्ठति स्म भवते वृषरूपी शाक्वरोऽथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिघूर्ण्य पशूनां छन्दसां निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्नमदयः सुरलोकम् चित्रमध्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयान् मोद इत्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदी इत्थमातहसि ते सह गोपैः गेहगस्त्वमववात पुरेश ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।